मूलाधरगां नित्यपुष्टां करिष्यति ईश्वरेण सर्वभूतानां तामिह बह्वये श्रियम् सरस्वयो गन्धो गन्धर्वेषु तयद्यशः दैवो यो मानुषो गन्धः समागन्धः सुरभिरुजुषताम् सरस्वयो गन्धो गन्धर्वेषु तयद्यशः दैवो यो मानुषो गन्धः समागन्धः सुरभिरुजुषताम् श्रीवाराहिदेव्यै नमः गन्धोदकेन स्नापयामि श्रीवाराहिदेव्यै नमः गन्धोदकेन स्नापयामि गन्धोदकस्नानानन्तरम् आवाहिष्ठेते शुद्धोदकस्नानम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् जय श्रीमद्रमारमण गोविन्द गोविन्द यज्ञः मध्यवर्गां तपसां वन्दे वैरवचनीं कर्मफले प्रतिष्ठां दुर्गां देवीं शरणमहापुरपते सकलशतरसे नमः अग्ने त्वं वानयामव्य अस्मान् स्वस्तिभर्गदुर्गाणि विश्वा गोष्ठपृथ्वे बहुलान भुर्वे भवातोगायतनयार्जयोः विश्वानिनो दुर्गः जातवेदस्मिन् ब्रह्मणावादमुदादबर्हि अग्ने अत्रं मनसा गृणानो अस्माकं बाध्यविता तनूनां कर्णामुख्योतः मानरुद्रमग्निगन्धमेन परमात्मस्थात् सनः दुर्गाणि विश्वा क्षामद्देवविदिताद्यग्निः रत्नाशिकमेभ्योद्धरेशनाक्षः दानव्यसि स्वां च आज्ञातनवं पुत्रयस्मात् स्मभ्यं च भगवानजस्व गोभिर्दिष्टमभिजोनिषिक्तं तवेन्द्रविष्णो धनुसञ्चरेव नागस्य पृष्ठमभिदं वसानो वैष्णवीं लोकहिमालयन्ताम् आत्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् तन्नो दुर्गः प्रचोदयात् ॐ श्री वाराहिदेवी नमः चंद्रां हिरण्मयीं लक्ष्मीं जातवेद ममावह तां महावह जातवेद लक्ष्मीमनपगामिनीं यस्यां हिरण्यं बिन्देयं कामश्वं पुरुषाणहम् अश्वपूर्वाभ्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपस्त्वये श्रीर्मा देवी च शतां तां स्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं वृत्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह बह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेरस्यतां त्वां वृणे आदित्यवर्णे तपसोऽभिजाता वनस्पतिस्तव वृक्षोतबिल्वः तस्य फलानि तपसानुदन्तमायान्तरायास्तभाया अलक्ष्मीः उपयतु मां देवसखः कीर्तिष्ठमनिनाशः प्रादुर्भूतात्मराष्ट्रेत्तं कीर्तिवृत्तं दधातु मे शुद्धभासामलां ज्येष्ठालक्ष्मीर्नाशयाम्यहम् अभूतमसमृद्धिं च सर्वान्यन्दत मे गृहात् गन्धद्वारान्दराथर्षां नित्यपुष्टां करीषिणीं ईश्वरे गोदर्वभूतानां ताभिहोमस्त्वये श्रियं मनसः काममातोदुं वाचः सत्यमसेमहि अशोनानो रोपमन्नस्य मनुश्रीश्वयताम्यजः तद्दमेन प्रजा भूतामरिसम्भवकर्तमा श्रियं वासज मे कुले मातरं पद्ममालिनीम् आवस्त्रजन्तु स्निग्धानकृष्णेदवसमे गृहे
निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो नमः आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो नमः तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभोदङ्गाबोधा योऽश्वान् इन्द्रियं पुरुषामहं यस्सुतः प्रयतो भूत्वा दुहुजादाच्यमन्वहं श्रियः पञ्चदशश्रीकामस्वतं जपेद आनन्दः कर्दमस्तेव निक्लेदैतविश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवता पद्मानने पद्मभूरो पद्माक्षे पद्मशुम्भवे त्वं मां भजस्व पद्माक्षे येन सोऽघ्नमुलभाम्यहम् अश्वदायुधगोदायि धनधाये भवसि माता विष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्र बृहस्पतिर्वरुणं धनमश्नुते वैनतेजसोमं पिबसोमं पिबोरुद्रः सोमं धनस्य सोमिनो मह्यं दधातु सोमिनि न क्रोधो न जमात्सर्यो न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वरुषं तदेति भावरि दिवो अग्रस्य विद्युतः रोहं सर्वबीजान्यपब्रह्मद्विषोदिः पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व व्यासा पद्मासनस्था विपुलकटितटे पद्मभद्रायताक्षि गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैः मणिगणखचितैः स्नापिता हेमकुम्भैः नित्योसा पद्महस्ता मम वसुगृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां लक्ष्मीः सरस्वती सर्वमङ्गलमाङ्गल्ये सर्वाधिके नारायणे नमः वररूपिण्ये नमः ओं क्रोडनाये नमः ओं कौलमुख्ये नमः ओं जगदाम्बायै नमः ओं तारुण्ये नमः ओं विश्वेश्वर्ये नमः ओं षड्ढ्यण्ये नमः ओं चक्रिण्ये नमः ओं खड्गशूलगदाहस्ताये नमः ओं मुखधारिण्ये नमः ओं सरकादे समायुक्ताये नमः भक्तानां हयप्रदाये नमः इष्टाभ्यदायिन्ये नमः घोराये नमः महाघोराये नमः महामायाये नमः वार्ताल्ये नमः जगदेश्वर्ये नमः अन्धे नमः गन्धे नमः जम्भे नमः मोहन्ये नमः स्तम्भे नमः देवेश्ये नमः चतुराशिन्ये नमः अष्टभुजाये नमः सुदरहस्ताये नमः उन्मत्तभयोकाष्टाये नमः कपिललोचनाये नमः पञ्चम्ये नमः भोगेश्वे नमः नीलमप्रभाये नमः अञ्जनाद्यप्रतीकाशाये नमः सिंहारूढाये नमः त्रिलोचनाये नमः श्यामलाये नमः रमाये नमः ईशान्ये नमः नीराये नमः इन्दिरावरसन्निभाये नमः धनस्थहनसमोहिताये नमः कपिलाये नमः कलात्मकाये नमः अम्बिकाये नमः जगद्धारिण्ये नमः भक्तोपद्रवराशिन्ये नमः सगुणाये नमः निष्कलाये नमः विद्याये नमः नित्याये नमः विश्वशङ्कर्ये नमः महारूपाये नमः महेश्वर्ये नमः महेन्द्रिताये नमः विश्वव्यापिन्ये नमः धैर्ये नमः पशूनां भयङ्कर्ये नमः कालिकाये नमः भयदाये नमः पदमांसमहाप्रतिजाये नमः जयभैरव्ये नमः कृष्णाङ्गाये नमः परमेश्वरवल्लभाये नमः सुधाये नमः स्तुत्ये नमः सुरेशनाये सुरेशज्ञे नमः ब्रह्मादिवर्ताये नमः स्वरूपाये नमः सुराणां भयप्रदाये नमः वराहदेशप्रदाये नमः सोमरावर्ते नमः रोधन्ये नमः नीलास्याये नमः शुभदाये नमः हरिभवारण्ये नमः शत्रूणां स्तम्भनकारिण्ये नमः शत्रुनवतिस्तम्भनकारिण्ये नमः शत्रुनवतिस्तम्भकारिण्ये नमः शत्रुनक्षतम्भनकारिण्ये नमः शत्रुनमुखस्तम्भन्ये नमः शत्रुनिष्कास्तम्भन्ये नमः शत्रूणां निग्रहकारिण्ये नमः इष्टाङ्कारिण्ये नमः सर्वशत्रुक्षयङ्कर्ये नमः सर्वशत्रुसाधनकारिण्ये नमः सर्वशत्रुदेशकारिण्ये नमः भैरवीप्रियाये नमः मन्त्रात्मकाये नमः यन्त्ररूपिण्ये नमः तन्त्ररूपिण्ये नमः पीठात्मकाये नमः देवदेव्ये नमः श्रेयस्कर्ये नमः चित्रार्थप्रदायिन्ये नमः भक्तालक्ष्मी
विनाशिन्ये नमः संपत्प्रदाये नमः सौख्यकारिण्ये नमः बाहोराहये नमः स्वप्रवाराहये नमः भगवते नमः ईश्वर्ये नमः सर्वाराध्याये नमः सर्वमजाये नमः सर्वलोकात्मकाये नमः महिषासुराय नमः ओं श्री वाराही देव्यै नमः नानाविध परिमलपत्र पुष्पाक्षतान् समर्पयामि धर्माघरापयामि